जत्राः स्थिरैरङ्गै स्तुष्ट्वास्तनोभिः वषेमदेव हिकञ्जदायुः स्वस्ति न इन्द्रवृद्धश्रव

त्वम् हा। सच्चिदानन्दाश्रिते त्वम् प्रत्यक्षम् ब्रह्मासे त्वम् ज्ञानमयो विज्ञानमयोऽसे सर्वम् जगदिदम् त्वत्तोजायते सर्वम् जगदिदम् त्वत्स्तिष्ठते सर्वम् जगदिदम् त्वैलयमेष्यते सर्वम् जगदिदम् त्वयि प्रत्येते त्वम् भूमिरापो निलो नभः त्वम् चत्वारिवादाने त्वम् गुणत्रयातीतः त्वमवस्थात्रयातीतः त्रयातीतः त्वम् देहत्रयातीतः विष्णुस्त्वम् रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वम् वायुस्त्वम् सूर्यस्त्वम् चन्द्रमास्त्वम् ब्रह्म भूर्भुवः सु गणादे पूर्वमुच्चार्यवर्णादे एं, एं तदनन्तरम् अनुस्वारः परतरः अर्घेन्दुलसितम् रारेण रा <coughs> <coughs> ेवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्तिः प्रचोदयात् एकदन्तम् चतुरहस्तम् आशमङ्कुशधारिणम् रदञ्च वरदम् हस्तेर्बिभ्राणम् मोषकध्वजम् रक्तम् लम्बोदरं सूर्पकर्णकं रक्तवाससं रक्तगन्धानुयुक्ताङ्गं रक्तपुष्पै सुरोदितं भक्ता दुःखं दिनन्देवं जगत्कारणमच्युतम् आविर्भूतञ्च सृष्ट्यालो प्रकृतेः पुरुषातरम् एवं ध्यायति योगे योगिनां वरः गणोतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरवरदमूर्तये नमः एतदर्वशीर्षयोधीते सब्रह्म भूयाय कल्पते स सर्वविघ्ने बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात्रमुच्यते सायमधेयानो दिवसवृतम् पावन्नाशयते प्रातरधेयानो रात्रिवृतम् पावन्नाशयते सायं प्रातः प्रयुञ्जान प्राद्धियानो पविध्ण भवते धर्मार्थ्ष्वाम मौक्षण्च बिंदते तिदम चर्वचेर्षम शिष्रायन देयं दोयदि मौहाद्धान्यते सपवियान भवते सहस्रावर्द्धनाध्ययं गामध्धिते तंदमने नसाधयेत गणपतिमिंजते स वा आवते चतुथा मनश्नम जपते स विद्यावान्वतेथर्म्यम ब्रह्म विद्यान

नौनो सह्यंग वह तेजस्विधे तमस्तु माँ विदिषावे